मद्योद्भवे भुवयिलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रष्टवोभिरुषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीशतनुम् भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धा ज्ञानप्रदं नरहरिं भगवन् प्रपद्ये वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्या प्रियाय द्रुतकामतनुं भजे त्वाम् रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्त्यैकवत्सलममत्सरः शुभान्तम् मस्याकृतिं भुवननाथ भजे भवन्तम् वर्षे हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मटकामठाङ्गम् संसेवते पितृगण प्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषो प्रियया धरण्याम् संसेवितो महितमन्त्रनुति प्रभेदैः दंष्ट्राग्ररुष्टगणपृष्ठगरिष्ठवश्मा त्वं पाहि विघ्ननुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसक परिपाहि भूमन् लाक्षेर्करूपमयि शाल्मलेन्दुरूपम् द्वीपे भजन्ति कुशनामनि वह्निरूपम् क्रौञ्चेम्बुरूपमत वायुमयम् च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैः ध्रुवादिभिः उडुप्रकरैर्ग्रहैश्च उच्चादिकेष्ववयवेष्वभिकल्प्यमान्यैः त्वं शिंशुमारवपुष महतामुपास्यः सन्ध्यासुरन्धिनरकम् मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तम् लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदा गुरुगेहनाथ मद्योद्भवे।